नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः कर्मयोगमिति तृतीय अध्यायात् समुद्धृतः एकचत्वारिंशः श्लोकः अहमत्र पठामि। तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पात्मानं प्रजहिह्येनं ज्ञानविज्ञाननाशनम्। अतः श्लोकस्य पदच्छेदः तस्मात् त्वम् इन्द्रियाणि आदौ नियम्य भरतर्षभ पात्मानं प्रजहि हि येनं ज्ञानविज्ञाननाशनम्। अनन्तरं श्लोकस्य अन्वयः भो भरतर्षभ तस्मात् त्वम् आदौ इन्द्रियाणि नियम्य ज्ञानविज्ञाननाशनं पात्मानं येनं प्रजहि हि। अन्ते श्लोकस्य सारांशश्च भो भरतर्षभ अर्जुन अतः प्रथमतया त्वम् इन्द्रियाणि संयम्य ज्ञानविज्ञानान् हन्तुकामं स्वभावं कामं त्यज। धन्यवादः।